वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। शरदिन्दुसुन्दररुचिश्चेतसि सा मे गिरां देवी अपहृत्य तमः सन्ततम् अर्थानखिलान् प्रकाशयत्। नमः सर्वेभ्यः। मित्राणि, अधुना वयं साहित्यदर्पणे दशमपरिच्छेदे यमकालङ्कारं पठामः। अयम् अलङ्कारः बहुषु परीक्षासु समायाति। इदानीम् SSB छात्राणां कृते काण्ट्राक्ट् टीचर् मध्ये ये छात्राः प्रयतमानाः सन्ति तेषां कृते पुनः OSSTT परीक्षायामपि प्रश्नः समायास्यति। अतः भवन्तः किञ्चित् ससावधानं पश्यन्तु। अत्र मूलं पुस्तकम् अस्ति साहित्यदर्पणस्य, एतद् आधारेण वयं पठामः। तर्हि चलतु आरभामहे। अत्र भवन्तः पश्यन्तु, यमकालङ्कारस्य लक्षणं प्रदत्तम् अस्ति। सत्यर्थे पृथगर्थायाः स्वरव्यञ्जनसंहतेः क्रमेण तेनैवावृत्तिः यमकं विनिगद्यते इति। तर्हि लक्षणं स्पष्टं स्यात्। सति अर्थे पदच्छेदः, सति अर्थे पृथक् अर्थायाः इति पदच्छेदः, स्वरव्यञ्जनसंहतेः इति एकं पदं, क्रमेण तेन एव आवृत्तिः यमकं विनिगद्यते। एतत् सेकेण्ड् लैन् किञ्चित् भवन्तः पश्यन्तु, किमुच्यते? तेन एव आवृत्तिः यमकं विनिगद्यते। तेन नाम तेन क्रमेण, तेन क्रमेण यदि तस्य आवृत्तिः भवति तर्हि तत् यमकम् इति विनिगद्यते। गद्यते गदव्यक्तायां वाचि नाम कथ्यते इति अर्थः। तर्हि यमकं नाम किं? कुत्र यमकं भवति? इदानीं चिन्तयतु। 1 2 1 2 1 2 इति अस्ति। तर्हि 1 2 1 2 इति किं भवति अत्र? तेन एव क्रमेण आवृत्तिः भवति खलु। यदि क्रमसमानः अस्ति, आवृत्तिः पुनः पुनः आवृत्तिः भवति, तर्हि तत्र यमकं भवति। परन्तु कस्य उच्यते? स्वरव्यञ्जनसंहतेः। तर्हि अन्वयः कथं भविष्यति? स्वरव्यञ्जनसंहतेः। इदानीं स्वरव्यञ्जनसंहतिः, संहतिः नाम समूहः। तर्हि स्वरव्यञ्जनसंहतिः कीदृशी अस्ति? पृथगर्था अस्ति। तर्हि पृथगर्थायाः स्वरव्यञ्जनसंहतेः तेन एव क्रमेण आवृत्तिः अस्ति चेत् तत् यमकम् इति विनिगद्यते। पुनः किमस्ति? अर्थे सति अर्थः तु भवति। सति अर्थे अस्ति खलु। तर्हि अर्थः अस्ति, परन्तु पृथक् अर्थायाः स्वरव्यञ्जनसंहतेः, स्वरस्य पुनः व्यञ्जनस्य। इदानीं स्वरव्यञ्जनं नाम किं? शब्द। तर्हि शब्दयोः, शब्दे तु स्वरवर्णः अपि भवति, व्यञ्जनवर्णः अपि भवति। तर्हि स्वरव्यञ्जनसमूहस्य पृथक् अर्थायाः भिन्नार्थकस्य, नाम क्वचित् सार्थकत्वं भवति, क्वचित् निरर्थकत्वमपि भवति। तर्हि पृथक् अर्थायाः स्वरव्यञ्जनसंहतेः तेन क्रमेण एव अथवा तेन एव क्रमेण आवृत्तिः यमकम् इति विनिगद्यते नाम कथ्यते। तर्हि पश्यतु, एतस्य अधः लिखितमस्ति ग्रन्थकारेण साक्षात्। अत्र द्वयोः अपि पदयोः क्वचित् सार्थकत्वं क्वचित् निरर्थकत्वं भवति। पदद्वयमस्ति, परन्तु पदयोः कुत्रचित् सार्थकत्वं नाम अर्थः भवति, कुत्रचित् अर्थः न भवति। यत्र अर्थः एव नास्ति तर्हि तत्र निरर्थकत्वं भवति। यत्र अर्थः अस्ति तर्हि तत् पदं सार्थकं भवति। क्वचित् एकस्य सार्थकत्वम्। इदानीं पश्यतु, यदि पदद्वयम्, इदानीम् अजीत अजीत इति अस्ति, तर्हि क्वचित् पदद्वयं सार्थकं भवति। अत्र किमस्ति? क्वचित् एकस्य सार्थकत्वम् अपरस्य निरर्थकत्वं। क्वचित् एकस्य सार्थकत्वं भवति, क्वचित् एकस्य निरर्थकत्वं भवति। अत उक्तं सत्यर्थे इति अर्थे सति तेन एव क्रमेण इति दमो मद। अत्र तेन एव क्रमेण किमर्थम् उक्तम्? अत्र पश्यतु, दमो इति अस्ति। दमो इत्यत्र अत्र किं किम् अस्ति? द अ म ओ। अत्र चत्वारः वर्णाः सन्ति। मोद इत्यत्र म ओ
द अ एवं तर्हि म ओ द अ अत्रापि म ओ द अ अत्र ये चत्वारः वर्णाः सन्ति अत्रापि सन्ति समानाः परन्तु अत्र यथा क्रमः अस्ति दकार परे अकार पुनः मकार पुनः ओकार अत्र तथा नास्ति अत्र आदौ म अस्ति तर्हि अत्र क्रमभेदः अस्ति तर्हि क्रमभेदः भवति चेत् तत्र यमकालङ्कारः न भवति तर्हि यमकालङ्कारः कथं भवति यत्र समानः क्रमः अस्ति पुनः तेन एव क्रमेण आवृत्तिः भवति तत्रैव यमकः भवति अत उक्तं सत्यर्थे इति अतः सत्यर्थे नाम अर्थे सति इति उक्तं तेन एव क्रमेण इति इदमोद वस्तुतः अत्र सत्यर्थे किमर्थम् उक्तं क्वचित् अर्थः भवति क्वचित् अर्थः न भवति तर्हि अर्थः अस्ति परन्तु आवृत्तिः अपि भवति परन्तु यदि क्रमः नास्ति तर्हि तत्र यमकालङ्कारः न भविष्यति तर्हि तेन क्रमेण आवृत्तिः अस्ति चेत् तत्र किं भवति यमकालङ्कारः भवति इत्यादेः विविक्तविषयत्वं सूचितम् अत्र दमो मोद इत्यादेः विविक्तविषयत्वं सूचितं नाम विभेदः अस्ति अत्र समानः क्रमः नास्ति अतः पुनः वस्तुतः विविक्तविषयत्वम् इति किमर्थम् उक्तं यदि वयं स्वरूपतः साम्य पुनः नाम अत्र विभेदः अस्ति इति केचन वदन्ति विविक्तविषयत्वम् इति सूचितं नाम दमो मोद इत्यादि विविक्तविषयत्वम् एतच्च पादपादार्धश्लोकावृत्तित्वेन पादाद्यावृत्तेश्च अनेकविधतया प्रभूतम् अभेदं प्रभूततमम् अभेदं किमस्ति पादपादार्धश्लोकवृत्तितया नाम यदि वयम् एतत् किञ्चित् आलोचयामः तर्हि कुत्रचित् यमकश्लोके पदगतरूपेण पादार्धरूपेण श्लोकार्धरूपेण पादार्ध नाम श्लोकस्य अर्ध श्लोकवृत्तिरूपेण मध्ये तत्र किं भवति भेदः अपि भवति नाम प्रभूतम् अभेदं पादार्धश्लोकवृत्तित्वेन पादाद्यावृत्तेः च अनेकविधतया अनेकभेदः भवति कस्य यमकस्य प्रभूततमम् अभेदं किमुक्तं नाम यदि वयम् अन्त्यगत अवयवस्य आवृत्तिं पश्यामः तर्हि तत्र अनेके प्रकाराः भेदयुक्ताः भवन्ति परन्तु अत्र अस्माकं परीक्षादृष्ट्या यदि वयं पश्यामः यदि तत्र आगच्छति स्वरव्यञ्जनसंहतेः क्रमेण आवृत्तिः किम् उच्यते यमकम् उच्यते यमकालङ्कारे किं भवति तेन एव क्रमेण आवृत्तिः भवति यदि क्रमः नास्ति तर्हि यमकालङ्कारः न भवति कस्य आवृत्तिः भवति स्वरव्यञ्जनसंहतेः कीदृशायाः पृथगर्थायाः अर्थः भवति न वा अर्थः भवति एवम् एतस्य उदाहरणमपि दीयते नवपलासपलासवनं पुरः स्फुटपरागपरागतपङ्कजं मृदुलतान्तलतान्तमलोकयत सः सुरभिं सुरभिं सुमनोहरैः इति तर्हि पश्यतु दिङ्मात्रम् उदाह्रियते इति उच्यते तर्हि यदि अस्माभिः अत्र दृश्यते नवपलास अत्र पलास पलास इति पश्यतु पलास अत्र यथा अस्ति अत्रापि समानः अस्ति क्रमः अपि समानः अस्ति अत्रापि स्वरवर्णव्यञ्जनवर्णः अस्ति अत्रापि स्वरवर्णव्यञ्जनवर्णः अस्ति तर्हि स्वरव्यञ्जनसंहतेः यदि आवृत्तिः भवति आवृत्तिः नाम किं रिपिटेशन् भवति चेत् पुनः पुनः आवृत्तिः भवति चेत् तर्हि तत्र यमकालङ्कारः भवति समानक्रमः अपि अस्ति अत्र पकार परे अ पुनः ल पुनः आ तदनन्तरं श तदनु अ अत्रापि समानः क्रमः अस्ति पलास पलास वनं पुरः स्फुट पराग परागत पङ्कजम् इति मृदुलतान्तं लतान्तम् अत्र लतान्त लतान्त इत्यत्रापि किमस्ति समानः क्रमः अस्ति पुनः आवृत्तिः अपि भवति पुनः सः सुरभिं सुरभिं सुमनोहरैः अत्रापि सुरभि सुरभि अत्र पश्यतु सुरभि सुरभि इत्यत्र यथा सुरभि एकत्र अस्ति पुनः तदनु अपि सुरभि अस्ति समानः सुरभि अपि अत्र पराग पराग लतान्त लतान्त पुनः पलास पलास इति तर्हि पश्यतु उदाहरणे स्पष्टता भवति तर्हि अत्र अस्ति खलु अर्थः अपि अस्ति पुनः वस्तुतः एषः श्लोकः तु शिशुपालबद्धमहाकाव्यस्य अस्ति माघकाव्यस्य अतः
अत्र तथा चातुर्यं माघे सन्ति त्रयो गुणाः इति उच्यते। अतः तस्य काव्यचातुर्यमपि अस्माभिः दृश्यते। पश्यतु अत्र किं किं कथं कथं यमकालङ्कारस्य प्रवृत्तिः भवति। अत्र यतोहि स्वरव्यञ्जनसंहतेः आवृत्तिः अस्ति अतः अत्र यमकालङ्कारः भवति। परन्तु लक्षणं किञ्चित् भवान् पश्यतु। अत्र किम् उक्तं लक्षणे? कुत्रचित् द्वयोः पदयोः क्वचित् सार्थकत्वं, नाम इदानीं पलासपलास अस्ति परन्तु द्वयोः सार्थकता अस्ति। नाम पलासपलास इत्यत्र एकं पलाश भवति वनम्, एकत्र पलास भवति वनम्, एकत्र भवति पत्रं, पलासपत्रं। तर्हि उभयोः सार्थकता अस्ति, परन्तु क्वचित् एकस्य सार्थकत्वं परागपरागतपङ्कजम् इत्यत्र पश्यतु। स्फुटपराग, अत्र परागपरागतपङ्कजम् इति अस्ति। तर्हि किमस्ति पश्यतु, स्फुटपरागपरागत। तर्हि यदि वयं पश्यामः परागपराग इत्यत्र एकं तु पराग अस्ति, पराग नाम पुष्करजः इति कथ्यते, नाम पुष्करात् जातः। परन्तु अन्यः यः पराग अस्ति सः परागतपङ्कजम् इति अस्ति। एकः तु स्फुटपराग इति अस्ति, एकः अस्ति परागत इत्यस्य पराग। तर्हि द्वितीयः यः पराग अस्ति सः केवलं पराग न, सः तु परागत इत्यस्य पराग। तर्हि तकार विना परागस्य अर्थः न भवति द्वितीयपरागे। प्रथमः यः परागः अस्ति सः परागः किमस्ति? अत्र पुष्करजः इति, पुष्करज पराग। परन्तु द्वितीयपरागे परागत इत्यस्य पराग वर्तते। तर्हि वस्तुतः द्वितीयः यः परागः दृश्यते अत्र, एषः शब्दः परागतशब्दः। तर्हि परागतशब्दे केवलं पराग इत्यस्य अर्थः न भवति। परागत नाम युक्तं, पङ्कजयुक्तम् इति। तर्हि अत्र उभयोः परागयोः एकः सार्थकः एकः निरर्थकः भवति। पुनः क्वचित् अपरस्य निरर्थकम् एवमपि भवति। यथा पश्यतु द्वयो किम् अस्ति तदनन्तरं मृदुलतान्तलतान्त, अत्र मृदुलतान्तलतान्तं द्वितीयलतान्तं तु अस्ति, परन्तु अत्र प्रथमः यः अस्ति मृदुल, मृदुल इत्यस्य लकार, मृदुल इति शब्दस्य पुनः तान्त, तान्त इति अस्ति खलु, तान्त लतान्त इति। तर्हि लतान्त इति मेलयित्वा वयं लतान्त लतान्त पश्यामः, परन्तु प्रथमः यः लतान्त अस्ति सः तत्र मृदुलतान्त इति न, मृदुल इति एकं पदं, तान्त इति एकं पदं। तर्हि मृदुलशब्दस्य लकारेण सह यदा तान्त इति योज्यते तदानीं लतान्त इति शब्दः भवति। परन्तु द्वितीयलतान्त तु लतायाः अन्तभाग, नाम लतायाः अग्रभाग इति लतान्त। परन्तु प्रथमं मृदुलतान्त यः अस्ति तत्र तु मृदुलशब्दः अस्ति, अतः लतान्तभिन्नशब्दः नास्ति। यद्यपि श्लोके दृश्यते आवृत्तिः, परन्तु तत्र लकारः मृदुल इत्यस्य लकारः अस्ति, अतः प्रथमः लतान्त निरर्थकः भवति। तदनन्तरं लतान्त लतान्त इत्यत्र प्रथम लतान्त निरर्थकः अस्ति, यतोहि मृदुलशब्दस्य लकारः तत्र अस्ति। परागपराग इत्यत्र तु प्रथमः पराग सार्थकः अस्ति, परन्तु द्वितीयः पदः यः अस्ति सः तु निरर्थकः वर्तते, यतोहि गत इत्यस्य गकारः आगच्छति तत्र परागत इत्यस्य। तदनन्तरं किमस्ति? सुरभि, सुरभि। अत्र किमस्ति? सुरभिं सुरभिम् इत्यनयोः स्थले द्वितीयः यः सुरभि अस्ति सः सुरभिं सुरभिं सुमनोहरैः इति। तर्हि वस्तुतः अत्र प्रथमः यः सुरभि अस्ति सः सुरभि, तस्य अर्थः भवति सुगन्धि, सुगन्धित। परन्तु द्वितीयः यः अस्ति सः तु वसन्त ऋतुः वर्तते। तर्हि सुरभिं सुरभिम् इत्यनयोः स्थले यदि वयं पश्यामः द्वितीयः यः सुरभि अस्ति सः निरर्थकः, अत्र निरर्थकः, अत्र वसन्त ऋतोः अत्र वर्णना अस्ति, अतः एकः तु निरर्थकः अस्ति, एकः सार्थकः भवति। तर्हि अस्माभिः किं द्रष्टव्यं चेत्
यमकालङ्कारः कुत्र भविष्यति? यत्र स्वरव्यञ्जनसंहतेः, यथा पलास पलास, पराग पराग, लतान्त लतान्त, सुरभि सुरभि, सर्वत्र स्वरवर्णः अस्ति, व्यञ्जनवर्णः अस्ति। तर्हि यत्र आवृत्तिः भवति, क्रमेण आवृत्तिः अस्ति, रिपीट् भवति, सेम् टु सेम्, किमपि परिवर्तनं न भवति, तर्हि तत्र यमकालङ्कारः भवति। मोदोदमौ इत्यत्र तु न भवति, तत्रापि आवृत्तिः अस्ति स्वरव्यञ्जनसङ्घस्य, परन्तु क्रमः भिन्नः भवति चेत् न भवति। यदि वयं वदामः गीता गीता इति वदामः तर्हि यमक, परन्तु गीता तागी न भवति एवम्। अतः किञ्चित् अस्माभिः तत्र द्रष्टव्यं यमकः कुत्र भवति इति। तर्हि एवं प्रकारेण यमकालङ्कारस्य वर्णना कृता ग्रन्थकारेण। अत्र पदावृत्तिः अत्र लिखितमपि अस्ति, पश्यतु। अत्र पदावृत्तिः पलास पलास इति, सुरभिं सुरभिम् इत्यत्र च द्वयोः सार्थकत्वं केचन अपि स्वीकुर्वन्ति। पलास पलास इत्यत्र पलास पुनः पलास उभयोः सार्थकता अस्ति, यतोहि एकः तु पलासवनम्, एकः पलासपत्रं। पुनः सुरभिं सुरभिम् इत्यत्रापि सार्थकता अस्ति इति ग्रन्थकारेण स्वीकृतं। केनचित् नाम बहुभिः उच्यते न अत्र आवश्यकता नास्ति इति, परन्तु ग्रन्थकारः तु वदति सुरभिं सुरभिम् इत्यत्र तु उभयोः सार्थकता अस्ति। एकः सुगन्धः, एकः वसन्त ऋतु। लतान्त लतान्त इत्यत्र प्रथमस्य निरर्थकत्वं, प्रथमः लतान्तः अस्ति सः निरर्थकः, यतोहि पूर्वम् अहम् उक्तवान् मृदुलशब्दस्य लकारः अस्ति तत्र। पराग पराग इत्यत्र द्वितीयस्य निरर्थकत्वं, यतोहि परागत इत्यस्य पराग आगच्छति अंशः। एवं क्रमेण अन्यत्रापि अस्माभिः उदाहरणीयम् अस्ति, अन्यत्रापि द्रष्टव्यं कुत्र कुत्र आवृत्तिः भवति समानक्रमेण पुनः स्वरव्यञ्जनसङ्घस्य। तदनु यमकादौ भवेदैक्यं डलोर् बबोर् लरोस्तथा, यमकादौ इति अस्ति। तर्हि यमक आदि अलङ्कारे आदिकथनेन किम् आगच्छति? यमक श्लेष पुनः चित्र, चित्रालङ्कारे चित्रालङ्कारे किं भवति? समानः भवति। कयोः समानता भवति? तर्हि उक्तं यमकादौ भवेत् ऐक्यं डलोर् बबोर् लरोस्तथा, डकार लकारयोः, डकार लकारयोः पुनः बबो बकार वकारयोः, बकार वकारयोः पुनः लकार रकारयोः। तर्हि ल पुनः र यदि समानः अस्ति नाम उभयोः समानता भवति, डकार लकारयोः समानता भवति, बकार वकारयोः समानता भवति। यथा इदानीं पश्यतु, तत्र उदाहरणमपि दत्तमस्ति। किमस्ति इति उक्त तद् भुजलतान्त जडता, पश्यतु अत्र जलता जडता, तर्हि जलता एकत्र अस्ति जडता, अत्रापि स्वरवर्णव्यञ्जनमन्नः अस्ति, अत्रापि स्वरवर्णव्यञ्जनमन्नः अस्ति, समानक्रमेण आवृत्तिः भवति। परन्तु बहूनां मनसि शङ्का भवति, लकार अत्र अस्ति अत्र डकार अस्ति, परन्तु डकार लकार समान भवति, ऐक्यं भवति। कुत्र? यमकादि अलङ्कारे, यमक श्लेष चित्रालङ्कारे डकार लकारयोः, बकार वकारयोः, लकार रकारयोः समानता भवति, साम्यं भवति। एवं क्रमेण अत्र यमकालङ्कारः एवं स्वरूपं वर्तते। वस्तुतः एतत्तु पूर्वं पठितम् आसीत्, बहूनां छात्राणां जिज्ञासा आसीत्, महोदय कृपया यूट्यूब् मध्ये अपि पुनः भवतु, गूगुल् मीट् मध्ये एकवारम् अस्माभिः पठितम् आसीत्, अतः अन्येषां कृते अपि उपकाराय भविष्यति इति धिया पुनः मया पाठितम्। अस्तु, वयं पुनर्मिलामः। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः।